श्री आञ्जनेय अष्टोत्तरशतनामावळि ॐ आञ्जनेयाय नमः महा, ॐ महावीराय नमः महा, ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ मुद्राप्रदायकाय नमः ॐ अशोकवनिकाक्षेत्रे नमः ॐ सर्वमायाविभञ्जनाय नमः ॐ सर्वबन्धविमुक्त्रे नमः ॐ राक्षसविध्वंसकारकाय नमः ॐ परविद्यापरिहाराय नमः ॐ परशौर्यविनाशनाय नमः ॐ परमन्त्रनिराकर्त्रे नमः ॐ परमन्त्रप्रभेदकाय नमः ॐ सर्वग्रहनाशिने नमः ॐ भीमसेनसहायकृते नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातदृमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वयन्त्रात्मकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभुवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्पत्प्रदायकाय नमः ॐ कपिसेनानायकाय नमः ॐ भविष्यच्चतुराननाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ चञ्चलद्वालसन्नद्धलम्बमानशिखोज्ज्वलाय नमः ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः ॐ महाबलपराक्रमाय नमः ॐ कारागृहविमोचकाय नमः ॐ शृङ्खलाबन्धमोचकाय नमः ॐ सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः ॐ रामधूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ केसरीपुत्राय नमः ॐ सीताशोकनिवारणाय नमः ॐ अञ्जनागर्भसम्भूताय नमः ॐ बालार्कसदृशाननाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ वज्रकायाय नमः ॐ महाद्युतये नमः ॐ चिरञ्जीविने नमः ॐ रामभक्ताय नमः ॐ दैत्यकार्यविघातकाय नमः ॐ अक्षहन्त्रे नमः ॐ काञ्चनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः ॐ लङ्किनीभञ्जकाय नमः ॐ श्रीमते नमः ॐ सिंहिकाप्राणभञ्जकाय नमः ॐ गन्धमादनशैलस्थाय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ शूराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ सुरार्चिताय नमः ॐ महातेजसे नमः ॐ रामचूडामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गडाक्षाय नमः ॐ वार्धिमैनाकपूजिताय नमः ॐ कपलीकृतमार्ताण्डमण्डलाय नमः ॐ विजितेन्द्रियाय नमः ॐ रामसुग्रीवसन्धात्रे नमः ॐ महिरावणमर्दनाय नमः ॐ स्फटिकाभाय नमः ॐ वागधीशाय नमः ॐ नवव्याकृतिपण्डिताय नमः ॐ चतुर्बाहुवे नमः ॐ दीनबन्धुवे नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः ఓం సజీవనగాహర్త్రే నమో ఓ శుచయే నం దృఢవ్రత వామి నమ కాళనేమి ప్రమనాయ నమ్మ ఓం హరిమర్కటర్కటాయ నమ ఓం దాంట్సన్నాం శతకంఠమృతే నమో ఓం యోగినే నమ్మ ॐ रामकथालोलाय नमः ॐ सीतान्वेषणपण्डिताय नमः वज्रदंष्ट्राय नमः वज्रनखाय नमः रुद्रवीर्यसमुद्भवाय नमः ॐ इन्द्रजित्प्रहितामोघब्रह्मास्त्रविनिवारकाय नमः ॐ पार्थध्वजाग्रसंवासिने नमः ॐ शरपञ्जरभेदकाय नमः ॐ दशबाहुवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बवत्प्रीतिवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवादुरन्धराय नमः इति श्री आञ्जनेय अष्टोत्तरशतनामावळि सम्पूर्णम्